नमस्ते प्रिय प्रेक्षकाः। अत्र अस्माकं चर्चा विषयः दिग्ग्रहयोग सम्बन्धी एव। अत्र दिग्ग्रहयोग चर्चाविषये अद्य कुज शुक्रयोः योगः एव दिग्ग्रहयोगः एव अहं चर्चां करोमि। प्रकरणं प्रथमतया अहं ब्रवीमि। अस्य प्रकरणम् इत्थं भवति। गोपो मल्लोददक्षः परयुवतिरथः द्यूतकृत् सासुरेड्ये। सासुरेड्ये असुरेड्येन सह वर्तते इति सासुरेड्यः। असुरेड्यः इत्यस्य असुराचार्यः शुक्रः इत्यर्थः। सुरेड्यः देवाचार्यः गुरुः। असुरेड्यः असुराचार्यः शुक्रः। अतः ससुरेड्येन असुरेड्येन सह शुक्रेण सह कुजः कीदृशं नरं जनयति? गोपं जनयति, मल्लं जनयति, दक्षं जनयति, परयुवतिरथं जनयति, पुनः द्यूतकृतौ जनयति। अत्र गोपः गोपः इत्यस्य गां पालयति इति गोपः। सः गोपालः भवति, सः मल्लः भवति, सः बाहुयोद्धा भवति, सः कायिकप्रदर्शन अभ्यास विषये समर्थः भवति, मल्लः भवति, योद्धा भवति इत्यर्थः। ईदृशजनस्य अस्य योग संयोगात् रक्षिपुरुषविभागे, मिलिटरी विभागे, रेल्वे प्रोटेक्शन फोर्स विभागे च कर्माणि लब्धुं ते शक्ताः भवन्ति इत्यपि अवगन्तुं शक्यते। सः परयुवतिरथः भवति। कुजशुक्रयोगे परयुवतिरथः, परस्य युवतिषु सः रथः तत्परः भवति। अथवा अस्मिन् समाजे अस्मिन् काले स्वकुलम् उत्सृज्य अन्यकुलस्त्रीषु रथः भवति इत्यपि वक्तुं शक्यते। सः द्यूतकृत् भवति। सः द्यूतविषये सः द्यूतकृत् भवति, द्यूतं करोति इति द्यूतकृत्। सः द्यूतादि धनार्जनक्रीडासु तत्परः भवति। आङ्ग्लभाषायां सः गैम्ब्लर् भवति। सः लोटरी अधिष्ठित द्यूत विषयेषु अस्य बुद्धिः। स्वस्य धनं सः विनियोजयति। अत्र कुजः साहसिकः भवति। कः भवति साहसिकः? यत्कार्यं तु यः असमीक्ष्य करोति सः साहसिकः। वितौट् प्रॉपर थिंकिंग he will jump and he will invest his money. He won't think whether he will lose or gain. तादृश जनः एव साहसिकः भवति इत्यर्थः। धन्यवादः।